ओम श्री गणेशाय नमः। श्री जगदम्बिकायै नमः। श्री दुर्गा सप्तशती द्वितीयोऽध्यायः। आइए सज्जनों, हम इस वीडियो पर द्वितीय अध्याय के उच्चारण को शुद्धता, स्वर और लय से बोलने का अभ्यास करेंगे। हम एक श्लोक को 2 बार बोलेंगे, तो एक बार आपको सुनना है और दूसरी बार आपको साथ में उच्चारण करना है, जिससे आपका शुद्धता और स्वर लय दोनों ही बढ़िया हो जाएंगे। ठीक है, तो दुर्गा सप्तशती पाठ सीखें का प्लेलिस्ट इस चैनल पर है। पार्ट 1 प्रथम अध्याय का अपलोड है। अगर उसको अभी तक आपने नहीं देखा है तो उसको पहले देखें और उसके बाद ही द्वितीय अध्याय इसका अभ्यास करें। तो आइए हम अभ्यास प्रारंभ करते हैं। ओम द्वितीयोऽध्यायः विनियोगः। ओम मध्यम चरित्रस्य विष्णुर्ऋषिः महालक्ष्मीर्देवता उष्णीच्छन्दः शाकम्भरी शक्तिः दुर्गा बीजं वायुस्तत्त्वं यजुर्वेदः स्वरूपं श्रीमहालक्ष्मी प्रीत्यर्थं मध्यम चरित्र पाठे विनियोगः। ध्यानम्। ओम अक्षस्त्रक परशुं गदेषु कुलिशं पद्मं धनुषकुण्डिकाम्। ओम अक्षस्त्रक परशुं गदेषु कुलिशं पद्मं धनुषकुण्डिकाम्। दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनम्। दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनं। शूलं पाशसुदर्शने च दधतीं हस्तैः प्रसन्नाननाम्। शूलं पाशसुदर्शने च दधतीं हस्तैः प्रसन्नाननाम्। सेवे शैरिभमर्दनीमिह महालक्ष्मीं सरोजस्थितां। सेवे शैरिभमर्दनीमिह महालक्ष्मीं सरोजस्थिताम्। ॐ ह्रीं ऋषिर्वाच देवासुरमबोधयुद्धं पूर्णमब्धशतं पुरा। देवासुरमबोधयुद्धं पूर्णमब्धशतं पुरा। महिषे सुराणामधिपे देवानां च पुरन्दरे। महिषे सुराणामधिपे देवानां च पुरन्दरे। तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितं। तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितं। जित्वा च सकलान् देवानिन्द्रो भून्महिषासुरः। जित्वा च सकलान् देवानिन्द्रो भून्महिषासुरः। ततः पराजिता देवा पद्मयोनिं प्रजापतिम्। ततः पराजिता देवाः पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेष गरुणध्वजौ। पुरस्कृत्य गतास्तत्र यत्रेष गरुणध्वजौ। यथावृत्तं तयोस्तदवन् महिषासुरचेष्टितं। यथावृत्तं तयोस्तदवन् महिषासुरचेष्टितं। त्रिदशाः कथयामासुर्देवाभिभवविस्तरम्। त्रिदशाः कथयामासुर्देवाभिभवविस्तरम्। सूर्येन्द्राग्न्यनिलेन्दूनां यमस्य वरुणस्य च। सूर्येन्द्राग्न्यनिलेन्दूनां यमस्य वरुणस्य च। अन्येषां चाधिकारांसा स्वयमेवाधितिष्ठति। अन्येषां चाधिकारांसा स्वयमेवाधितिष्ठति। स्वर्गान्निराकृताः सर्वे तेन देवगणा भुवि। स्वर्गान्निराकृताः सर्वे तेन देवगणा भुवि। विचरन्ति यथा मर्त्या महिषेण दुरात्मना। विचरन्ति यथा मर्त्या महिषेण दुरात्मना। एतद्वः कथितं सर्वममरारिविचेष्टितम्। एतद्वः कथितं सर्वममरारिविचेष्टितम्।
शरणं वः प्रपन्नाः स्मो वधस्तस्य विचिन्त्यताम् शरणं वः प्रपन्नाः स्मो वधस्तस्य विचिन्त्यताम् इत्थं निशम्य देवानां वचांसि मधुसूदनः इत्थं निशम्य देवानां वचांसि मधुसूदनः चकारकोपं शम्भुश्च भ्रुकुटिकुटिलाननौ चकारकोपं शम्भुश्च भ्रुकुटिकुटिलाननौ ततोऽतिकोपपूर्णस्य चक्रिणो वदनात्ततः ततोऽतिकोपपूर्णस्य चक्रिणो वदनात्ततः निश्चक्राममहत्तेजो ब्रह्मणः शङ्करस्य च निश्चक्राममहत्तेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तच्चैक्यं समगक्षत निर्गतं सुमहत्तेजस्तच्चैक्यं समगक्षत अतीव तेजसः कूटं ज्वलन्तमिव पर्वतम् अतीव तेजसः कूटं ज्वलन्तमिव पर्वतं ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र तत्तेजः सर्वदेव शरीरजम् अतुलं तत्र तत्तेजः सर्वदेव शरीरजम् एकस्थं तदभून्नारी व्याप्तलोकत्रयं तुषा एकस्थं तदभून्नारी व्याप्तलोकत्रयं तुषा यदभूच्छाम्भवं तेजस्तेना जायत तन्मुखं यदभूच्छाम्भवं तेजस्तेना जायत तन्मुखं यामेन चाभवन्केशा बाहवो विष्णुतेजसा यामेन चाभवन्केशा बाहवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मं मध्यं चैन्द्रेण चाभवत् सौम्येन स्तनयोर्युग्मं मध्यं चैन्द्रेण चाभवत् वारुणेन च जङ्घोरो नितम्बस्तेजसा भुवः वारुणेन च जङ्घोरो नितम्बस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तदङ्गुल्यौर्कतेजसा ब्रह्मणस्तेजसा पादौ तदङ्गुल्यौर्कतेजसा वसूनां चकराङ्गुल्यः कौबेरेण च नासिका वसूनां चकराङ्गुल्यः कौबेरेण च नासिका तस्यास्तु दन्ताः सम्भूताः प्राजापत्येन तेजसा तस्यास्तु दन्ताः सम्भूताः प्राजापत्येन तेजसा नयनत्रितयं जज्ञे तथा पावकतेजसा नयनत्रितयं जज्ञे तथा पावकतेजसा भ्रुवौ च सन्धयोस्तेजः श्रवणामनिलस्य च भ्रुवौ च सन्धयोस्तेजः श्रवणामनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिवा अन्येषां चैव देवानां सम्भवस्तेजसां शिवा ततः समस्तदेवानां तेजोराशिसमुद्भवाम् ततः समस्तदेवानां तेजोराशिसमुद्भवाम् तां विलोक्यमुदं प्रापो रमरामहि सार्दिताः तां विलोक्यमुदं प्रापो रमरामहि सार्दिताः शूलं शूलाद्विनिष्कृष्य ददौ तस्यै पिनाकधृक शूलं शूलाद्विनिष्कृष्य ददौ तस्यै पिनाकधृक चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः शङ्खं च वरुणः शक्तिं ददौ तस्यै हुतासनः शङ्खं च वरुणः शक्तिं ददौ तस्यै हुतासनः मारुतो दत्तवांश्चापं बाणपूर्णे तथे सुधे मारुतो दत्तवांश्चापं बाणपूर्णे तथे सुधे वज्रमिन्द्रः समुत्पाद्य कुलिशादमराधिपः वज्रमिन्द्रः समुत्पाद्य कुलिशादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामयिरावताद्गजात् ददौ तस्यै सहस्राक्षो घण्टामयिरावताद्गजात् कालदण्डाद्यमो दण्डं पाशं चाम्बुपतिर्ददौ कालदण्डाद्यमो दण्डं पाशं चाम्बुपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्माकमण्डलुं
प्रजापतिश्चाक्षमालां ददौ ब्रह्माकमण्डलुं समस्तरोमकूपेषु निजरश्मीन्दिवाकरः समस्तरोमकूपेषु निजरश्मीन्दिवाकरः कालस्य दत्तवान् खड्गं तस्याश्चर्म च निर्मलं कालस्य दत्तवान् खड्गं तस्याश्चर्म च निर्मलं क्षीरोदश्चामलं हारामजरे च तथाम्बरे क्षीरोदश्चामलं हारामजरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नूपुरौ विमलौ तद्वद् ग्रीवैयकमनुत्तमम् नूपुरौ विमलौ तद्वद् ग्रैवेयकमनुत्तमम् अङ्गुलीयकरतनानि समस्तास्वङ्गुलीषु च अङ्गुलीयकरतनानि समस्तास्वङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुं चाति निर्मलं विश्वकर्मा ददौ तस्यै परशुं चाति निर्मलम् अस्त्राण्यनेकरूपाणि तथा वेद्यं च दंशनम् अस्त्राण्यनेकरूपाणि तथा वेद्यं च दंशनम् अमलान् पङ्कजां मालां शिरस्युरसि चापराम् अमलान् पङ्कजां मालां शिरस्युरसि चापराम् अददज्जलधिस्तस्यै पङ्कजं चातिशोभनम् अददज्जलधिस्तस्यै पङ्कजं चातिशोभनम् हिमवान् वाहनं सिंहं रत्नानि विविधानि च हिमवान् वाहनं सिंहं रत्नानि विविधानि च ददाव शून्यं सूर्यापानपात्रं धनाधिपः ददाव शून्यं सूर्यापानपात्रं धनाधिपः शेषश्च सर्वनागेशो महामणिविभूषितं शेषश्च सर्वनागेशो महामणिविभूषितं नागहारं ददौ तस्यै धत्ते यः पृथिवीमिमां नागहारं ददौ तस्यै धत्ते यः पृथिवीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिताननादोच्चैः साट्टहासं मुहुर्मुहुः सम्मानिताननादोच्चैः साट्टहासं मुहुर्मुहुः तस्यानादेन घोरेण कृत्स्नमापूरितं नभः तस्यानादेन घोरेण कृत्स्नमापूरितं नभः अमायताति महता प्रतिशब्दो महानुभूत् अमायताति महता प्रतिशब्दो महानभूत् चुक्षुभो सकलालोकाः समुद्राश्च च कंपिरे चुक्षुभो सकलालोकाः समुद्राश्च च कंपिरे चचालवसुधा चेलुः सकलाश्च महीधराः चचालवसुधा चेलुः सकलाश्च महीधराः जयति देवाश्च मुदा तामोचुः सिंहवाहिनीं जयति देवाश्च मुदा तामोचुः सिंहवाहिनीं तुष्ट उर्मुनयश्चैनां भक्तिनम्रात्ममूर्तयः तुष्ट उर्मुनयश्चैनां भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरारयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरारयः सन्नद्धाखिलसैन्यास्ते समुत्तस्थोरुदायुधाः सन्नद्धाखिलसैन्यास्ते समुत्तस्थोरुदायुधाः आह किमेतदिति क्रोधा दाभास्य महिषासुरः आह किमेतदिति क्रोधा दाभास्य महिषासुरः अभ्यधावत तं शब्दमशेषैरसुरैर्वृतः अभ्यधावत तं शब्दमशेषैरसुरैर्वृतः साददर्श ततो देवीं व्याप्तलोकत्रयां तिष्वा साददर्श ततो देवीं व्याप्तलोकत्रयां तिष्वा पादाक्रान्त्यानतभुवं किरीटोल्लिखिताम्बरां पादाक्रान्त्यानतभुवं किरीटोल्लिखिताम्बरां शोभिताशेषपातालां धनुर्जानिः स्वनेन तां शोभिताशेषपातालां धनुर्जानिः स्वनेन ताम् दिशो भुजसहस्रेण समन्ताद्व्याप्य संस्थितां दिशो भुजसहस्रेण समन्ताद्व्याप्य संस्थितां
ततः प्रववृते युद्धं तया देव्यासुरद्विषां ततः प्रववृते युद्धं तया देव्यासुरद्विषां शस्त्रास्त्रैर्बहुधा मुक्तैरादीपितदिगन्तरम् शस्त्रास्त्रैर्बहुधा मुक्तैरादीपितदिगन्तरम् महिषासुरसेनानीश्चिक्षुराख्यो महासुरः महिषासुरसेनानीश्चिक्षुराख्यो महासुरः युयुधे चामरश्चान्यैश्चतुरङ्गबलान्वितः युयुधे चामरश्चान्यैश्चतुरङ्गबलान्वितः रथानामयुतैः षड्भिरुदग्राख्यो महासुरः रथानामयुतैः षड्भिरुदग्राख्यो महासुरः अयुध्यतायुतानां च सहस्रेण महाहनुः अयुध्यतायुतानां च सहस्रेण महाहनुः पञ्चाशदभिश्च नियुतैरशिलोमा महासुरः पञ्चाशदभिश्च नियुतैरशिलोमा महासुरः अयुतानां शतैः षड्भिर्बाष्कलो युयुधे रणे अयुतानां शतैः षड्भिर्बाष्कलो युयुधे रणे गजवाजिसहस्रौघैरनेकैः परिवारितः गजवाजिसहस्रौघैरनेकैः परिवारितः वृतोरथानां कोट्या च युद्धे तस्मिन् युध्यता वृतोरथानां कोट्या च युद्धे तस्मिन् युध्यता बिडालाख्योयुतानां च पञ्चाशदभिरथायुतैः बिडालाख्योयुतानां च पञ्चाशदभिरथायुतैः युयुधे संयुगे तत्र रथानां परिवारितः युयुधे संयुगे तत्र रथानां परिवारितः अन्ये च तत्रायुतशो रथनागहयैर्वृताः अन्ये च तत्रायुतशो रथनागहयैर्वृताः युयुधुः संयुगे देव्या सह तत्र महासुराः युयुधुः संयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा हयानां च वृतो युद्धे तत्राभून्महिषासुरः हयानां च वृतो युद्धे तत्राभून्महिषासुरः तोमरैर्बिन्धिपालैश्च शक्तिभिर्मुसलैस्तथा तोमरैर्बिन्धिपालैश्च शक्तिभिर्मुसलैस्तथा युयुधुः संयुगे देव्या खड्गैः परशुपट्टिशैः युयुधुः संयुगे देव्या खड्गैः परशुपट्टिशैः केचित् चिक्षुपुः शक्तिः केचित् पाशांस्तथा परे केचिच्च चिक्षुपुः शक्तिः केचित् पाशांस्तथा परे देवीं खड्गप्रहारैस्तु ते तां हन्तुं प्रचक्रमुः देवीं खड्गप्रहारैस्तु ते तां हन्तुं प्रचक्रमुः सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी अनायस्तानना देवी स्तूयमानासुरर्षिभिः अनायस्तानना देवी स्तूयमानासुरर्षिभिः मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽपि क्रुद्धो धुतशठो देव्या वाहनकेसरी सोऽपि क्रुद्धो धुतशठो देव्या वाहनकेसरी चचारासुरसैन्येषु वनेष्विवहुतासनः चचारासुरसैन्येषु वनेष्विवहुतासनः निःश्वासान्मुमुचेयाश्च युध्यमाना रणेऽम्बिका निःश्वासान्मुमुचेयाश्च युध्यमाना रणेऽम्बिका ता एव सद्यः सम्भूता गणाः शतसहस्रशः ता एव सद्यः सम्भूता गणाः शतसहस्रशः युयुधुस्ते परशुभिर्बिन्धिपालाशिपट्टिशैः युयुधुस्ते परशुभिर्बिन्धिपालाशिपट्टिशैः नाशयन्तोऽसुरगणान् देवी शक्त्युपबृंहिताः नाशयन्तोऽसुरगणान् देवी शक्त्युपबृंहिताः अवादयन्तपटहान् गणाः शङ्खांस्तथा परे अवादयन्तपटहान् गणाः शङ्खांस्तथा परे
मृदंगाश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे। मृदंगाश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे। ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः। ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजघान महासुरान्। खड्गादिभिश्च शतशो निजघान महासुरान्। पातयामास चैवान्यान् घण्टास्वनविमोहितान्। पातयामास चैवान्यान् घण्टास्वनविमोहितान्। असुरान् भुवि पाशेन बद्ध्वा चान्यान् कर्षयत्। असुरान् भुवि पाशेन बद्ध्वा चान्यान् कर्षयत्। केचिद्विधा कृतास्तीक्ष्णैः खड्गपातैस्तथा परे। केचिद्विधा कृतास्तीक्ष्णैः खड्गपातैस्तथा परे। विपोथितानि पातेन गदया भुवि सेरते। विपोथितानि पातेन गदया भुवि सेरते। वेमुश्च केचिद्रुधिरं मुसलेन वृषं हताः। वेमुश्च केचिद्रुधिरं मुसलेन वृषं हताः। केचिन्निपतिता भूमा भूमौ भिन्नाः शूलेन वक्षसि। केचिन्निपतिता भूमौ भिन्नाः शूलेन वक्षसि। निरन्तराः सरौघेण कृताः केचिद्रणाजिरे। निरन्तराः सरौघेण कृताः केचिद्रणाजिरे। स्येनानुकारिणः प्राणान् मुमुचुस्त्रीदशार्दनाः। स्येनानुकारिणः प्राणान् मुमुचुस्त्रीदशार्दनाः। केषांश्चिद्बाहवश्छिन्नाश्छिन्नग्रीवास्तथा परे। केषांश्चिद्बाहवश्छिन्नाश्छिन्नग्रीवास्तथा परे। शिरांसि पितुरन्येषा मन्ये मध्ये विदारिताः। शिरांसि पितुरन्येषा मन्ये मध्ये विदारिताः। विच्छिन्नजङ्घास्त्वपरे पेतुरोर्व्यां महासुराः। विच्छिन्नजङ्घास्त्वपरे पेतुरोर्व्यां महासुराः। एकबाहवक्षिचरणाः केचिद्देव्या कृताः। एकबाहवक्षिचरणाः केचिद्देव्या कृताः। छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिताः। छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिताः। कबन्धायुयुधुर्देव्या गृहीतपरमायुधाः। कबन्धायुयुधुर्देव्या गृहीतपरमायुधाः। ननितुश्चापरे तत्र युद्धे तूर्यलयाश्रिताः। ननितुश्चापरे तत्र युद्धे तूर्यलयाश्रिताः। कबन्धाक्षिन्नशिरसः खड्गशक्तृष्टिपाणयः। कबन्धाक्षिन्नशिरसः खड्गशक्तृष्टिपाणयः। तिष्ठ तिष्ठेति भासन्तो देवी मन्ये महासुराः। तिष्ठ तिष्ठेति भासन्तो देवी मन्ये महासुराः। पातितैरथनागास्वैरसुरैश्च वसुन्धरा। पातितैरथनागास्वैरसुरैश्च वसुन्धरा। अगम्या सा भवत्तत्र यत्रा भूत्समहारणः। अगम्या सा भवत्तत्र यत्रा भूत्समहारणः। शोणितौघा महानद्यः सद्यस्तत्र प्रसुस्त्रुभुः। शोणितौघा महानद्यः सद्यस्तत्र प्रसुस्त्रुभुः। मध्ये चासुरसैन्यस्य वारणासुरवाजिनां। मध्ये चासुरसैन्यस्य वारणासुरवाजिनां। क्षणेन तन्महासैन्यमसुराणां तथाम्बिका। क्षणेन तन्महासैन्यमसुराणां तथाम्बिका। निन्नेक्षयं यथा वह्निस्तृणदारुमहाचयम्। निन्नेक्षयं यथा वह्निस्तृणदारुमहाचयम्। स च सिंहो महानादमुत्सृजन्धुतकेसरः। स च सिंहो महानादमुत्सृजन्धुतकेसरः। शरीरेभ्यो मरारीणामसूनिव विचिन्वति। शरीरेभ्यो मरारीणामसूनिव विचिन्वति। देव्या गणैश्च तैस्तत्र कृतं युद्धं महासुरैः। देव्या गणैश्च तैस्तत्र कृतं युद्धं महासुरैः। यथैषां तुतुसुरदेवाः पुष्पवृष्टिमुचो दिवि। यथैषां तुतुसुरदेवाः पुष्पवृष्टिमुचो दिवि। ओम जय जय श्री मार्कंडेय पुराणे सावर्णिके मनवंतरे देवी महात्म्ये महिषासुर सैन्य नाम द्वितीयोस्तवः श्री जगदम्बाः चरण कमलार्पणमस्तु। मातु जगदम्बिकायै नमः। तो यह हमारा द्वितीय अध्याय पूरा हुआ सज्जनों। अब इसको 102 बार सुन करके विधिवत रूप से शुद्धता के साथ इस पाठ को तैयार कर लें और इसके हम अगले पाठ पर हम
तीसरे अध्याय का अभ्यास करेंगे। अगर आपको यह वीडियो हेल्पफुल लगा हो तो इसको लाइक अवश्य करें और अपने हृदय का भाव कमेंट के माध्यम से ज़रूर ही करें। हमको प्रसन्नता होती है। अच्छा लगा हो तो अच्छा, कहीं सुधार की आवश्यकता हो तो वह भी बताएं। और चैनल पर पहली बार आए हैं तो इसको सब्सक्राइब अवश्य कर लें कि अगला वीडियो अपलोड करते ही आपके पास पहुंच जाए। मिलते हैं अगले वीडियो पर, तब तक के लिए जय श्री राधे, जय श्री कृष्ण। आनंद से रहिए, अध्ययन करते रहिए।